आत्मरक्षा स्तोत्र। ओम परमेष्टि नमस्कारम सारम नवपदात्मकम आत्मरक्षाकरम वज्र पंजराभम स्मराम्यहम। ओम नमो अरिहंताणं शिरस्कं शिरसि स्थितम। ओम नमो सिद्धाणं मुखे मुखपटं वरम। ओम नमो आयर्याणं अंगरक्षातिशायिनी। ओम नमो उबज्झायाणं आयुधं हस्तयोर्दृढम। ओम नमो लोहि सव्वसाहूणं मोचके पादयो शुभे। ऐसु पंचन मुक्कारो शीला वज्रमय तले। सब भाव पनासनो वप्रो वज्रमयो बहि। मंगलानं च सव्वेशीं खादिरांगारखातिका। स्वाहान्तं च पदं गेयं परमं हवै मंगलं वप्रो परि वज्रमयं पिदानं देय रक्षणे। महाप्रभावा रक्षेयं क्षुद्रोपद्रवनाशिनी। परमेष्टि पदोद्भूता कथिता पूर्व सूरिभिः यष्टिवं कुरुति रक्षां परमेष्टि पदै सदा तस्य न स्याद्भयं व्याधिरादिश्चापि कदाचन। नमो अरिहंताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्झायाणं नमो लोयि सब्बसाहूणं। ऐसो पंचन मुक्कारो सब्बवावप्पनासनो मंगलानं च सव्वेसीं परमं हवै मंगलम्। अरहन्तो भगवन्त इन्द्रमयिता सिद्धाश्च सिद्धे स्थिता। आचार्या जिनशासनोन्नतिकरा पूज्या उपाध्यायका। श्री सिद्धांत सुपाठका मुनिवरा रत्नत्रयाराधका। पंचैते परमेष्टिनः प्रतिदिनं कुर्वन्तु वो मंगलं कुर्वन्तु नो मंगलम्। उपसग्गहरं पासं पासं वन्दामि गम्मगणमुक्कं विसहर विसनिन्नासं मंगलकल्याण आवासं विसहर फुल्लिङ्गमन्तं कण्ठे धारे जोस्यामणो। तस्य गहरोगमारी दुट्ठजराजन्ति उपसामं चिट्ठउदूरी मन्तुद्वजपणामो विभौ फलो होई। नरतिर्येषु बीजीवा पावन्ति न दुःखदो गच्छन्तु असमत्ते लब्धे चिन्तामणिक पबाय बब्बये पावन्ति विज्ञेनं जीवाय रामरं ठाणं ये सन्तो महायस। बतिब्बर निब्बरेण हियेण तादेव दिज्जबोहिं भवे भवे पास जिनचंद। ओम ह्रीं श्रीं ऐं अर्हं बं मं हं सं तं पं डं बं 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 मं हं हं सं सं तं तं पं पं डं डं वीं वीं श्रीं श्रीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय। नमो अर्हते भगवते श्रीमते ओम ह्रीं क्रौं मम पापं खण्डय खण्डय हन हन दह दह पच पच पाचय पाचय सिद्धं कुरु कुरु। ओम नमो अर्हं डं वीं क्ष्वीं हं सं डं बं बः पः क्षां क्षीं क्षूं क्षूं क्षैं क्षैं क्षौं क्षौं क्षं क्षं क्ष। ओम रं रां ह्रीं ह्रीं रूं रूं रैं रैं रौं रौं रं रः अस्याउसाय नमः। मम पूजकस्य ऋद्धिं वृद्धिं कुरु कुरु स्वाहा। ओम नमो अर्हते भगवते श्रीमते डह डह डह। मम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु। मम कार्य सिद्ध्यर्थं सर्व विघ्न निवारणार्थं श्रीमद्भगवते सर्वोत्कृष्ट त्रैलोक्यनाथार्चित पाद पद्म अर्हत परमेष्टि जिनेन्द्र देवाय देवादिदेवाय नमो नमः। मम श्री शांतिदेव पाद पद्म प्रसादात् सद्धर्म श्री बालायुरारोग्यैश्वर्याभिवृद्धिरस्तु स्वस्तिरस्तु धनधान्य समृद्धिरस्तु। श्री शांतिनाथो मां प्रसीदतु। श्री वीतरागदेवो मां प्रति प्रसीदतु। श्री जिनेन्द्रः परम मांगल्य नामधेयो ममेहामुत्र च सिद्धिं तनोतु। ओम नमो अर्हते भगवते श्रीमते श्री चिंतामणि पार्श्वनाथाय तीर्थंकराय रत्नरूपाय नमोऽस्तु चतुष्टय सहिताय धरणेन्द्र मणमौलि मंडिताय समवसरण लक्ष्मी शोभिताय इंद्र धरणेन्द्र चक्रवर्त्यादि पूजित पाद पद्माय केवल ज्ञान लक्ष्मी शोभिताय जिनराज महादेवाष्टादश दोष रहिताय षट्चत्वारिंशद्गुण संयुक्ताय परम गुरु परमात्मने सिद्धाय बुद्धाय त्रैलोक्य परमेश्वराय देवाय सर्वसत्वहितकराय धर्मचक्राधीश्वराय सर्वविद्या परमेश्वराय त्रैलोक्यमयिताय धरणेन्द्र पद्मावती सहिताय अतुल बल वीर्य पराक्रमाय अनेक दैत्य दानव कोटि मुकुट भृष्ट पाद पीठाय ब्रह्म विष्णु रुद्र नारद खेचर पूजिताय सर्व भव्य जनानंदकराय सर्व जीव विघ्न निवारण समर्थाय श्री पार्श्वनाथ देवादिदेवाय ते श्री जिनराज पूजन प्रसादात् मम सेवकस्य सर्वदोष रोग शोक भय पीड़ा विनाशनं कुरु कुरु सर्व शांतिं तुष्टिं पुष्टिं कुरु कुरु स्वाहा। ओम नमो भगवते श्री शांति देवाय सर्वाष्ट शांतिकराय राम ह्रीं रूं रैं रः अस्याउसा मम सर्व विघ्न शांतिं कुरु कुरु। श्री संगस्य जिनमणि प्रभसूरेः मम तुष्टिं पुष्टिं कुरु कुरु स्वाहा। श्री पार्श्वनाथ पूजन प्रसादात् मम अशुभ पाशुभान पापान छिन्दि छिन्दि मम अशुभ कर्मोपार्जित दुःखान छिन्दि छिन्दि। मम परदुष्ट जनकृत मंत्र तंत्र दृष्टि पुष्टि छल छिद्रादि दोषान छिंदि छिंदि मम अग्नि चोर जल सर्प व्याधि छिंदि छिंदि मारी कृतोपद्रमान छिंदि छिंदि डाकिनी शाकिनी भूत भैरवादि कृतोपद्रमान छिंदि छिंदि सर्व भैरव देव दानव वीर नर नार सिंह योगिनी कृत विज्ञान छिंदि छिंदि भुवनवासी व्यंतर ज्योतिषी विमानवासी देव देवी कृत दोषान छिंदि छिंदि अग्निकुमार कृत विज्ञान छिंदि छिंदि सनत कुमार कृत विज्ञान छिंदि छिंदि बिंदि बिंदि दीप कुमार बयान छिंदि छिंदि बिंदि बिंदि वात कुमार मेघ कुमार कृत विज्ञान छिंदि छिंदि बिंदि बिंदि इंद्रादि दश दिक्पाल देव कृत विज्ञान छिंदि छिंदि जय विजय अपराजितादि कृत विज्ञान छिंदि छिंदि राक्षस वैताल दैत्य दानव यक्षादि कृत दोषान छिंदि छिंदि नवग्रह कृत ग्राम नगर पीड़ाम छिंदि छिंदि सर्व अष्टकुल नाग जनित विषभयान सर्व ग्राम नगर देश रोगान छिंदि छिंदि सर्व स्थावर जंगम वृश्चिक दृष्टि विष जाति सर्पादि कृत द्विष दोषान छिंदि छिंदि सर्व सिंहाष्टापद व्याघ्र व्याल वनचर जीव वयान छिंदि छिंदि पर शत्रुकृत मारणोच्चाटन विद्वेषण मोहन वशीकरण आदि दोषान छिंदि छिंदि भिंदि भिंदि सर्वदेश पुरमारिम छिंदि छिंदि सर्व गो वृषभादि तिर्यग्मारिम छिंदि छिंदि सर्व वृक्ष फल पुष्पलतामारीं छिंदि छिंदि ओम नमो भगवती चक्रेश्वरी ज्वालामालिनी पद्मावती देवी अस्मिन् जिनेन्द्र भुवने आगच्छ आगच्छ एहि एहि तिष्ठ तिष्ठ बलिं गृहाण गृहाण मम धन धान्य समृद्धिं कुरु कुरु सर्व भव्य चीमानंदम कुरु कुरु सर्वदेश ग्रामपुर मध्य क्षुद्रोपद्रव सर्वदोष मृत्यु पीड़ा विनाशनम कुरु कुरु सर्व पर चक्र भय निवारणम कुरु कुरु सर्वदेश ग्रामपुर मध्य सुभिक्षम कुरु कुरु सर्व विघ्न शांतिम कुरु कुरु स्वाहा। ओम आं क्रौं ह्रीं श्रीं वृषभादि वर्धमानान्ताः चतुर्विंशति तीर्थंकर महादेवादिदेवाः प्रीयन्तां प्रीयन्तां मम पापानि शाम्यन्तु घोरोपसर्गाः सर्वविघ्नाः शाम्यन्तु। ॐ आं क्रौं ह्रीं श्रीं रोहिण्यादि महादेव्यः अत्र आगच्छन्तु आगच्छन्तु सर्वदेवताः प्रीयन्तां प्रीयन्ताम्। ॐ आं क्रौं ह्रीं श्रीं चक्रेश्वरी ज्वालामालिनी पद्मावती महादेवी प्रीयन्तां प्रीयन्ताम्। ॐ आं क्रौं ह्रं श्रीं माणिभद्रादि यक्षकुमार देवाः प्रीयन्तां प्रीयन्तां सर्वजिन शासन रक्षक देवाः प्रीयन्तां प्रीयन्तां। श्री आदित्य सोम मंगल बुध बृहस्पति शुक्र शनि राहु केतवः सर्वे नवग्रहाः प्रीयन्तां प्रसीदन्तु देशस्य राष्ट्रस्य पुरस्य राज्ञः करोतु शान्तिं भगवान् जिनेन्द्रः। यत्सुखं त्रिषु लोकेषु व्याधिं व्यसनवर्जितम् अभयं क्षेममारोग्यं स्वस्तिरस्तु च मे सदा। यदार्थं क्रियते कर्म स प्रीति नित्यमुत्तमं शान्तिकं पौष्टिकं चैव सर्वकार्येषु सिद्धिदम्। ॐ तं सन्तिं सन्तिगणं सन्तिन्नं सबवया सन्तिं थुणामिजिनं सन्तिं वियेउ मे स्वाहा। ओम वर कणय संख विद्युम मर गय गण सन्नियं विगयमोहं सत्तरि संयं जिनानं सब्बामर पूयं वंदे स्वाहा। ओम रोग जल जलन विसर चौरारि मैंद गैरण वयाइं पास जिन नाम संकीर्तनेन पसमंति सव्वाइं स्वाहा। ओम भवन वैमान मंतन जोईसवासी विमानवासी अजय के विदुट्ट देवा ते सब्बे उपसमन्तु मम स्वाहा। ओम नमो जिनानं शरणानं मंगलानं लघुत्तमानं राम ह्रीं रों रैं रौं रः अस्यावसा त्रैलोक्यललामभूताय क्षुद्रोपद्रव शमनाय अर्हते नमः स्वाहा। चत्तारि मंगलं अर्यन्ता मंगलं सिद्धा मंगलं साहु मंगलं केवली पन्नत्तु धम्मो मंगलम्। चत्तारि लोगुत्तमा अर्यंता लोगुत्तमा सिद्धा लोगुत्तमा साहु लोगुत्तमा केवली पन्नत्तु धम्मो लोगुत्तमो। चत्तारि शरणं प्रपज्जामि अर्यन्ते शरणं प्रपज्जामि सिद्धे शरणं प्रपज्जामि साहु शरणं प्रपज्जामि केवली पन्नत्तं धम्मं शरणं प्रपज्जामि। मंगलं भगवान् वीरो मंगलं गौतमः प्रभुः मंगलं स्थूलिभद्राद्या जैन धर्मोऽस्तु मंगलम्। दासानुदासाइव सर्वदेवा यदीयपादाब्जतले लुठन्ति मरुस्थली कल्पतरुसजीयाद्युगप्रदानो जिनदत्तसूरि। युगप्रदानो मणिदारी जिनचन्द्रसूरिः युगप्रदानो जिनकुशलसूरिः युगप्रदानो जिनचन्द्रसूरिः। उपसर्गाक्षयं यान्ति छिद्यन्ते विघ्नवल्लयः मनप्रसन्नतामेति पूज्यमाने जिनेश्वरे। सर्वमङ्गलमाङ्गल्यं सर्वकल्याणकारणं प्रदानं सर्वधर्माणां जैनं जयति शासनम्।